दत्तात्रेयं नमामि तं, दत्तात्रेयं नमामि तं। भूतप्रेतपिशाचात्या यस्य स्मरणमात्रतः दूरादेव पलायन्ते, दत्तात्रेयं नमामि तं। यन्नाम स्मरणादैन्यं पापं तापं च नश्यति, भीतिग्रहार्ति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रुस्फोटककुष्ठादि महामारी विषूचिका नश्यन्त्यन्येऽपि रोगाश्च दत्तात्रेयं नमामि तं। संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकद्रष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं। वैर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्छिष्यस्मरणात् सद्यो गतं नष्टादिलभ्यते, य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य यस्तवं भोगमोक्षप्रदस्येमं पठे दत्तप्रियो भवेत्, पठे दत्तप्रियो भवेत्।